लोकवीरं महापूज्यं सर्वरक्षाकरं विभुं पार्वतीश हृदयानन्दं साक्षात् प्रणमाम्यहम् पूज्यं विश्ववन्द्यं विश्वशम्भो प्रियंसुतं प्रभुपादनिरतारं साक्षात् प्रणमाम्यहम् मत्तमाताङ्गमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं साक्षात् प्रणमाम्यहम् कुलेश्वरं देवं अस्मत्शत्रुविनाशनम् अस्मदिष्टप्रदातारं साक्षात् प्रणमाम्यहम् तिलकं केरले केलिविग्रहं आदत्राणपरं देवं साक्षात् प्रणमाम्यहम् वेदस्यो नित्यं स्तोत्रं पठे नरः तस्य प्रसन्नो भगवान् साक्षात् वदति मानसे संकाशं नीलकुण्डलधारिणं नीलाम्बरधरं देवं वन्देऽहं ब्रह्मरत्नं मानं वामहस्ते रौद्रनेत्रं च दक्षिणे विरजत्कुण्डलधरं वन्देऽहं विष्णुनन्दनं